तेनुर्वागस्मान्नुपतिष्ठतैतु अयं मुहूर्तः सुमुहूर्तोऽस्तु एतस्मुहूर्तकाले सूर्याधीनानवानां ग्रहणोऽत्यन्त ओम केशवाय नमः नमो नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः श्रीकृष्णाय नमः श्रीकृष्णपरमात्मने नमो नमः शुभाभ्यां शुभतिथौ स्वस्ति श्रीकाङ्ग्रमोनेनः विश्वावसुनाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुणमासे बहुलपक्षे चाध्यतिथिः चतुर्थ्यां वाकरावासरस्तु अध्यवासरः स्थिरवासरवृत्तायां शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मङ्गलविशेषविशिष्टाय अस्यां शुभतिथौ लोककल्याणार्थं जगत्कुटुम्बिनः जगद्रक्षणार्थमोदीर्णस्य श्रीप्रसन्नाञ्जनेय स्वामी देवालये वार्षिक ब्रह्मोत्सव सन्दर्भे द्वितीय दिवसे गोमाता पूजां करिष्ये इति संकल्प्यः ध्यानम् ओं गणानान्त्वा गणपतिं ववामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां प्रणो देवी सरस्वती वादेवीर्वादिनीवती दीनामवित्रियवतुः श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् लक्ष्मीं श्रीरसमुद्रातनयां श्रीरङ्गरामेश्वरीं दासीभूतनमस्तदेवनिकां लोकैकदीक्षाङ्कुरां श्रीमन्मन्नकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां स्वान्द्रयोक्यपुष्पणिं सरोजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी सारसन्न मम सर्वदा पराङ्कुशोपादिपैर्बुद्राङ्कैर्वान्तिं कमलासनस्थां मालार्थकोटिप्रतिभाङ्गनेत्रामदेवं भाण्डकरीश्वरीन्द्रां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते पुल्लेन्दीवरकान्त्रियन्दुवदनं वरधावकं सप्रियं श्रीवत्साङ्गमदारहारतिलकं गोगोपसङ्गावृतं कलवेणुवादनपरं दिव्याङ्गभूषं वदे गोमातदेवताभ्यो नमो नमः ध्यायामि ध्यानमर्पयामि आवाहयामि आसनं नमस्कयामि नवरत्नगतसिंहासनं नमस्कयामि पादयोर्पाद्यं पाद्यं नमस्कयामि हस्तयोर्घ्यं अर्घ्यं समर्पयामि मुख्याधमनिवासं नमस्कयामि उपचारिकस्थानम् आपोष्ठामयोपवस्थानहोर्जेतदातनः मह्यरणादक्षिणे यावश्शिवतमोरसस्तस्य वार्येकेनः उषदेवमानः तस्मादङ्गमानमौल्यसक्षयाधिनमदः आपोजनयथा जनाः అక్షతల పసుపు కుంకుమ లైట్ దూరం నుంచి వేయనగా దూరాన్ని నిదానంగా ఓం కిరణ్యవర్ణాం కర్ణీం సవర్ణరజస్త్రయాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావః కామావః జాతవేదో లక్ష్మీమణపగామినీ యస్యాం హిరణ్యం విందేయం కామశ్వం పురుషాణః అశ్వగోర్మహామృతమధ్యామస్మినాథ ప్రబోధినీ శ్రియం దేవీమపత్మయే శ్రీర్మా దేవీ జుషరాం तांसोऽस्त्राङ्गण्यप्राकारामात्राञ्जलन्तीं दत्तां दर्पयन्तीं तते स्थितां वक्मुष्टां स्वामेन पत्मये श्रियं चन्द्रां प्रभातां यशोदां ज्वलन्तीं प्रियं लोके देवजुष्टामुदारां तां भद्रीं शरणमहं प्रपद्ये रक्षे वैश्वकान्तां वृणे आदित्यवर्णे तमसोऽपि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य वराणकमलानकन्दमायान्तरायास्तभाख्या उभयगमान् देवतकस्तेष्टविनाथः प्रादुर्भूतोऽस्तिराष्टेऽस्मिञ्जेत्युर्तिं ददातु मे शक्तिमासमान् ज्येष्ठामलक्ष्मेरणाजयाम्यहम् मधुमृत्तिं च सर्वाण्येव तमे गृहात् गन्धद्वारान्तराधरिषानित्यपुष्टाङ्करीषयो ईश्वरेण सर्वभूतानां त्वामेव पक्वये श्रियो श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु वरदत्ताममागोधिं वाजस्तस्य वशीमहि पशोनागन्धोपमन्यस्य महि शीर्षयदाक्षिषः कर्दमेन प्रजाभूतामहि सम्भवदग्धमा श्रियं भागणे मे कुले मातरं वक्ष्माणि आपस्कन्दुशिक्षाणि जिग्ने
समे गृहे निजदेवी मातरं श्रियं वासेवी कुले आर्द्रां यत्करणीं यस्मिन् सुवर्णां ये ममारणीं सूर्यां हिरण्मयीं लक्ष्मीं जानवेदो ममावः आर्द्रां यत्करणीं यस्मिन् पिङ्गलां रत्नमारणीं चन्द्रां हिरण्मयीं लक्ष्मीं जानवेदो ममावः ताममावः जानवेदो लक्ष्मीमनघगामिनीं यस्यां हिरण्यं प्रबोधङ्गाबोधाश्चोष्टां विन्देयं पुरुषाणां महादेवी च विद्महे विश्वपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्नानान्तरं दानमनोर्पयामि वस्त्रोभूस्त्रापि अक्षरालोर्पयनन्दस्योग्रङ्गणार्थे अक्षरालोर्पयन हरिद्रागुणलोर्पयन श्रीगुणलोर्पयामि आयने देवरायने दूर्वारोहन्दपुष्पणे तदाष्टमण्डलीकालसमुद्रस्य नक्षत्रं చేస్తున్నాడయ్యా ఓం కేశవాయ నమః నమో నారాయణాయ నమః మాధవాయ నమః గోవిందాయ నమః ఓం విష్ణవే నమః మధుసూదనాయ నమః త్రివిక్రమాయ నమః వామనాయ నమః శ్రీధరాయ నమః శ్రీకేశాయ నమః పద్మనాభాయ నమః దామోదరాయ నమః సంకర్షణాయ నమః వాసుదేవాయ నమః ప్రద్యుమ్నాయ నమః నిరుద్ధాయ నమః పురుషోత్తమాయ నమః దక్షిణాయ నమః నారసింహాయ నమః అచ్యుతాయ నమః జనార్దనాయ నమః ఉపేంద్రాయ నమః శ్రీకృష్ణాయ నమః భూమాదేవతాభ్యో నమో నమః నానావిధ పరమళపత్రపుష్పాక్షరాन् సమర్పయామి ధూపం భావయామి దశాగంగుకులోపేతం సుగంధం